व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं पंचमाध्यायस्य द्वितीयपादस्य व्याख्यानं महाभाष्यस्य प्रचलति। अद्य केशाद्वोन्यतरस्यां रजः कृष्या सुति परिषदो वलच् अत इनिठनौ व्रीह्यादिभ्यश्च एक गो पूर्वाठ्ठय नित्यं रूपादाहत प्रशंसयोर्यप एतेषां सूत्राणां व्याख्यानं भवति। केशाद्वोन्यतरस्याम् इति सूत्रस्य किं तात्पर्यम् इति विषये काशिकाकारः वदति। केश शब्दात् वह प्रत्ययः भवति मत्वर्थे विकल्पेन। तेन केश शब्दात् केशः अस्ति अस्य इति विग्रहे अनेन सूत्रेण मतुवर्थे वा प्रत्यय कृते सति केशव इति सिद्ध्यति। पक्षे च मतु प्रत्यये सति केशवान् इति भवति। एतद्विषये किंचित् विचारयति काशिकाकारः। ननु च प्रकृतम् अन्यतरस्यां ग्रहणम् अनुवर्तत एव मतु समुच्चयार्थं तत् इत्युक्तम्। अनेन तु इनिठिनौ प्राप्येते ततः चातुरूप्यं भवति केशवः केशी केशिकः केशवान् इति। अत्र अन्यतरस्याम् इति यद्ग्रहणं वर्तते तस्य कृते अयं विचारः अत्र प्रवर्तितः। यतोहि एतस्मात् सूत्रात् प्राक् प्राणिस्था दातो लजन्यतरस्याम् इति सूत्रात् अन्यतरस्याम् इति ग्रहणस्य अनुवृत्तिः स्यात्। तेनैव अत्र वैकल्पिकी प्रवृत्तिः वा प्रत्ययस्य भवितुमर्हेत्। किमर्थं पुनः केशाद्वोन्यतरस्य इति सूत्रे अन्यतरस्यां ग्रहणस्य प्रयोजनम् इति विषये जिज्ञासा विहिता काशिकाकारेण। तस्य उत्तरमपि दत्तम्। अर्थात मतु समुच्चयार्थम अत्र तत्प्रत्ययः तत्र अन्यतरस्यां ग्रहणं कृतं वर्तते। तत्र प्रश्नः भवति अन्यतरस्याम् इति कथन अन्यतरस्याम् इत्यस्य अनुवृत्तौ सत्यां पक्षे मतु प्रत्ययः स्यादेव। किमर्थम् अत्र पुनः तत्र अन्यतरस्यां ग्रहणं मतु समुच्चयार्थं। तदा उच्यते अत्र वस्तुतः केशाद्वोन्यतरस्याम् इति अन्यतरस्यां ग्रहणात् अत्र इनिठनौ प्रत्ययौ अपि प्राप्यते। तेन वह प्रत्ययः अपि स्यात् अन्यतरस्यां ग्रहण सामर्थ्यात् मतु प्रत्ययोऽपि स्यात्। इनिठनौ इति
इति औ अपि स्याताम् एतदर्थम् अत्र अन्यतरस्यां ग्रहणं कृतं वर्तते। तेन अत्र चत्वारि रूपाणि भवन्ति अत्र मतु प्रत्ययान्तस्य केशशब्दस्य। केशवः इति वा प्रत्यये कृते सति, केशी इति इनि प्रत्यये कृते सति, केशिकः इति ठन प्रत्यये कृते सति, केशवान् इति मतु प्रत्यये कृते सति। तो एवं चत्वारः प्रयोगाः अत्र मतुवर्थ प्रत्ययान्ताः भवन्ति। अत्र पुनः एकं वार्तिकं वर्तते, व प्रकरणे अन्येभ्योऽपि दृश्यते इति वक्तव्यम्। अर्थात यह व प्रत्ययस्य विधानमत्र वर्तते, तो न केवलं केश शब्दात् तत्र व प्रत्ययानि प्रत्ययाः भवन्तु, अपितु अत्र अन्येभ्यः प्रकृतिभ्यः अपि व प्रत्ययस्य विधानं भवति इति अनेन चिन्त्यते। तत्र तावत् के एवं भूताः प्रयोगाः यस्य कृते व प्रकरणे अन्येभ्यो दृश्यते इति वक्तव्यम् इति वार्तिकम् उपन्यस्तम् अत्र काशिकाकारेण। तद्विषये काशिकाकारः स्वयमेव उदाहरणान् प्रस्तौति। मणिवः, हिरण्यवः, कुररावः, कुमारावः, राजीवं, कुंजावः, इष्टकावः, बिंबावः एवं रूपेण। मणिः अस्ति अस्य, हिरण्यम् अस्ति अस्य, कुररा अस्ति अस्य, कुमारा अस्ति अस्य, राजी अस्ति अस्य, कुंजा अस्ति अस्य, इष्टका अस्ति अस्य, बिंबा अस्ति अस्य इति विग्रहे अत्र सर्वत्र वा प्रत्ययस्य विधाने सति मणिवः, हिरण्यवः, कुररावः, कुमारावः, राजीवं, कुंजावः, इष्टकावः, बिंबावः एतानि उदाहरणानि भवन्ति। अत्र विषये तत्र अत्र अग्रेपि काशिकाकारः वदति, अर्णवो लोपश्च अर्णसो लोपश्च अर्णशब्दादपि वा प्रत्ययस्य विधानं भवति। अत्र अर्णः अस्ति अस्य इति विग्रहे अत्र वा प्रत्ययस्य विधानम् अथ च अन्त्यस्य सकारस्य लोपोऽपि भवति। तेन अर्णवः इति रूपं जायते। छन्दसि वनिपौ च वक्तव्यो, अर्थात् अत्र छन्दसि विषये ई प्रत्ययः वनि प्रत्ययः इति प्रत्ययो द्वौ अपि प्रत्ययौ भवतः। वश्च मतुश्च व प्रत्ययो भवति, मतु प्रत्ययो भवति। यथा रथः अस्ति अस्य, अत्र ई प्रत्ययः भवति, तेन रथी इति भवति। रथीरभून् मुद्गलानि गविष्ठौ इति मन्त्रे रथीः इति शब्दस्य पाठः वर्तते। अत्र रथी इति शब्दः इनि प्रत्ययकृतेन भवतुमर्हति, रथी रथिनौ रथिना इति स्यात्। अत्र रथीः इति प्रयोगः वर्तते। ई प्रत्ययान्तः अयं रथी शब्दः वर्तते। एवं सुमङ्गलीर्यं वधूः इति मन्त्रेऽपि सुमङ्गलम् अस्ति अस्याः इति विग्रहे अत्र सुमङ्गलशब्दात् ई मतुवार्थकः प्रत्ययः वर्तते। सुमङ्गलीः तस्य इति रूपं जायते। वनि प्रत्ययस्य उदाहरणं भवति मघवानमयीं नमीमहे। मघवा तत्र मघः अस्ति अस्य इति मघवान् इति अत्र वनि प्रत्ययः वर्तते। मघवान् मीमहे, भगवानम् ईमहे एवं रूपेण अत्र एतस्य प्रयोगः वर्तते, वैदिकः प्रयोगः। एवमेव यथा पूर्वम् उक्तमासीत् व प्रत्ययः मतु प्रत्ययश्चापि भवति। तेन अत्र उद शब्दात् यदा वा प्रत्ययः स्त्रीविवक्षाम् उद्वा इति भवति। उद्वा च उद्वती च मतु प्रत्ययन्ते सति उद्वती इति रूपं जायते। एवमेव अपरम वार्तिकम् अत्र उपन्यस्तं काशिकाकारेण मेधारथाभ्यां मिरन्निरचौ वक्तव्यम्। मेधा शब्दात् रथ शब्दात् किं भवति? तत्र इरन् प्रत्ययः इरच् प्रत्ययः। यदा मेधा शब्द मेधा अस्ति अस्य
इति विग्रहे यदा इरन् प्रत्ययः तदा मेधिरः इति रूपं भवति। एवमेव रथशब्दात् रथः अस्ति अस्य इति रथिरः इरच् प्रत्ययः भवति। तो एवं रूपं व्याख्यानमत्र काशिकाकारेण विहितम् एतस्य सूत्रस्य। पश्यामः वयं भाष्यग्रन्थं। भाष्यकारः कीदृशं व्याख्यानं प्रस्तौति एतस्य सूत्रस्य। भाष्यकारः तत्र यानि वार्तिकानि दर्शितानि पूर्वं काशिकाग्रन्थे तानि वार्तिकानि वस्तुतः भाष्ये एव सन्ति। अतः भाष्यकारः केशाद्वो न तरसम् इति सूत्रविषयेण किमपि वक्ति, किन्तु यत्र येषां प्रयोगाणां स्वरूपं दृश्यते किन्तु विधायकं किमपि शास्त्रं नास्ति इति कृत्वा तत् शास्त्रम् अर्थवार्तिकरूपेण कात्यानोक्तम् अत्र प्रस्तौति भाष्यकारः। वप्रकरणे मणिहिरण्याभ्याम् उपसंख्यानं व प्रत्ययस्य विधान प्रकरणे। व प्रकरणे इत्युक्ते व मतुवर्थक व प्रत्यय विधान प्रसंगे यत्र केश शब्दस्य ग्रहणं भवति तथैव मणिशब्दस्य हिरण्यशब्दस्यापि ग्रहणं भवति इति एतस्य तात्पर्यं वर्तते। तेन मणिवः व प्रकरणे मणिहिरण्याभ्याम् उपसंख्यानं कर्तव्यं मणिवः हिरण्यवः। एतस्य विषये व्याख्यानमत्र कृतवान् तावत् काशिकाकारः व प्रकरणे अन्येभ्योऽपि दृश्यते इति एवं रूपेण एतस्य व्याख्यानं कृतवान्। तो किमर्थम् एतद् व्याख्यानं? यतो भाष्यकारेण केवलं तत्र मणिशब्दस्य हिरण्यशब्दस्यैव विषये अत्र विचारः कृतः वर्तते। व प्रकरणे मणिहिरण्याभ्याम् संख्यानं कर्तव्यम् इति वार्तिकमेव वार्तिककारस्य वर्तते। तत्र प्रयोगौ अपि दर्शितौ मणिवः हिरण्यवः इति, किन्तु काशिकाकारेण व प्रकरणे अन्येभ्योऽपि दृश्येत इति अन्येषामपि शब्दानां तत्र कुररा कुमारा राजी कुंजा इष्टका बिंबा एवं भूताः शब्दाः अत्र गृहीताः सन्ति। एतद्विषये अत्र किमपि भाष्यकारेण नोक्तं पश्यामस्तावत् अग्रे किमपि कश्चन विचारः भवेत् चेत् अग्रे वार्तिकं वर्तते छन्दसि वनिपौ च। छन्दसि विषये ई प्रत्ययः वनि प्रत्ययः च भवति। तत्र छन्दसि ई वनिपौ च वक्तव्यौ वश्च मतुप् च, अर्थात् व प्रत्ययो भवति मतुप् प्रत्ययः भवति। एवं चत्वारः प्रत्ययाः भवन्ति इत्यर्थः। रथिरभून् मुद्गलानि गविष्ठौ इति ई प्रत्ययान्तस्य उदाहरणं वर्तते। रथी इति रथा अस्ति, अस् इति रथीः। एवं सुमङ्गलम् अस्ति अस्याः इति सुमङ्गलीः। अतः अत्रापि ई प्रत्ययः वर्तते सुमङ्गलीरियं वधूः इति प्रयोगः वर्तते। ऋतवानहं क्षमतां ऋतवानं मघवानम् ईमहे। तो ऋतवानं मघवानम् इति एते शब्दाः वनिप्रत्ययान्तः वर्तन्ते। उदवा च उदवती च इति प्रयोगौ एतौ यौ वर्तेते तौ अत्र व प्रत्ययान्तः उद्वा इति वर्तते, उद्वती इति मतु प्रत्ययान्तः। तो एवं समेषामपि अत्र गणना कृता वर्तते। अग्रे तावत् वार्तिकं प्रस्तौति तत्र वार्तिककारः मेधा रथाभ्याम् इरनिरचौ। अर्थात् मेधा शब्दात् रथ शब्दात् अत्र इरन् प्रत्ययः इरच् प्रत्ययः इति एतौ प्रत्ययौ भवतः। अत्र इरन् प्रत्यये इरच् प्रत्यये स्वरूपे कश्चन भेदः नास्ति, तथापि स्वरे भेदः। इरन् प्रत्ययान्तः शब्दः आद्युदात्तः भवति, इरच् प्रत्ययान्तः शब्दः अन्तोदात्तः भवति। तत्र आद्युदात्त विधायकं सूत्रं वर्तते यनित्यादिर नित्यम् इति सूत्रेण इरन् प्रत्ययान्तः शब्दः नित्वात् नकारस्य संज्ञकत्वात्
अत्र नित्यादिनित्येन सूत्रेण आद्युदात्ता भवति। तेन मेधिरः यदा अत्र इरन् प्रत्ययः तदा आद्युदात्तः, यदा इरच् प्रत्ययः तदा अन्तोदात्तः भवति। अन्तोदात्त विधायकं शास्त्रं वर्तते चितः इति। चितः चित् प्रत्ययान्तः शब्दः अन्तोदात्तः भवति इति सूत्रस्य तात्पर्यं वर्तते। तो एवं एतेषां प्रयोगाणां स्थितिः यत्र वर्तते तेन मेधिरः रथिरः इति प्रयोगो अत्र साधितः। अत्र भाष्यकारः पुनः अपि किञ्चित् नवीनं प्रस्तौति। यस्य विषये संकेतः काशिकाकारेण पूर्वं कृतः आसीत् वप्रकरणे अन्येभ्योऽपि दृश्यते इति वक्तव्यम्। तद्विषये एव अत्र भाष्यकारः कथयति अपर आह वप्रकरणे अन्येभ्योऽपि दृश्यते इति वक्तव्यम्। बिम्बावं कुररावम् इष्टकावम् एवं अत्र एते प्रयोगाः वर्तन्ते। अत्र बिम्बः अस्ति अस्य, कुररः अस्ति अस्य, इष्टकः अस्ति अस्य, कुमारः अस्ति अस्य, एवं अत्र विग्रहः भवति। एकं सूत्रम् अपरं वर्तते अन्येभिः दृश्यते इति सूत्रेण अत्र व प्रत्यय परे पूर्वस्य अचः अत्र दीर्घः भवति। तेन कुररावः कुमारावः एवमेव कुञ्जावः इष्टकावः एवं एते प्रयोगाः सिद्ध्यन्ति। तो इत्थम् एतत्सूत्रस्य विचारः अत्र उभयत्र अर्थात् काशिकाग्रन्थे भाष्यग्रन्थे च सञ्जातः। अग्रे तावत् सूत्रं वर्तते रजः कृष्या सुति परिषदोर्बलच्। एतत् सूत्रं किं करोति, किं च तात्पर्यम् एतस्य एतद्विषये काशिकाकारः कथयति रजः प्रवृत्तिभ्यः प्रातिपदिकेभ्यः वलच् प्रत्ययः भवति मत्वर्थे। अर्थात् रजः शब्दात् कृषि शब्दात् कृषिसु इति शब्दात् एवमेव तत्र कृष शब्दात् कृषि शब्दात् आसुति शब्दात् परिषद शब्दात् एवं तो रजः शब्दात् कृषि शब्दात् सुति शब्दात् आसुति शब्दात् परिषद शब्दात् तेन रजः अस्ति अस्याः इति रजस्वला इति शब्दः वर्तते। अत्र रजः शब्दात् वलच् प्रत्ययः वर्तते। एवमेव कृषि अस्ति अस्य, अत्रापि कृषि शब्दात् वलच् प्रत्यये कृते कृषिवलः नाम कृषकः इत्यर्थः। एवमेव आसुति शब्दः वर्तते। आसुतिः अस्ति अस्य इति आसुतिबलः। आसुतिबलः इत्युक्ते शौण्डिकः यः सुरादिकं विक्रीणाति सः आसुतिबलः भवति। आसुति अस्ति अस्य इति आसुतिबलः। एवं परिषद्बलः, परिषत् अस्ति अस्याः सः परिषद्बलः राजा। बल इति दीर्घत्वम्। अत्र आसुतिबलः कृषिबलः अत्र दीर्घः भवति। केन तथा पूर्वोक्तम् अन्येभिः दृश्यते इति सूत्रेण अत्र दीर्घत्वम् इति कारणः विषयनियमार्थः। अत्र इति कारणं यत् वर्तते तद् विषयनियमार्थं विषयस्य नियमनं भवति। सर्वत्र सम्बध्यते तेनेह न भवति रजः अस्मिन् ग्रामे। तो रजः अस्मिन् ग्रामे इति तत्र रजस्वलः ग्रामः इति प्रयोगः न भावते। तत्र अर्थविशेष प्रयोगाय एव तत्तत् प्रातिपदिकात् निर्दिष्ट प्रातिपदिकात् तत्तत् प्रातिपदिकात् नहीं निर्दिष्ट प्रातिपदिकात् रजा इति प्रातिपदिकात् कृषि इति प्रातिपदिकात् आसुति इति प्रातिपदिकात् परिषद इति प्रातिपदिकात् बलच् प्रत्ययः भवति अर्थविशेष संपादनाय।
तेन भिन्नार्थे तस्य प्रवृत्तिर्न भवति इत्यर्थः। अतएव अत्र अग्रे वार्तिकमपि वर्तते। वलच् प्रकरणे अन्येभ्योऽपि दृश्यते इति वक्तव्यम्। वलच् प्रकरणेऽपि अन्येभ्यः अपि शब्देभ्यः अर्थात् प्रजाः कृषि आसुति परिषद एतेभ्यः अतिरिक्तेभ्यः अपि शब्देभ्यः वलच् प्रत्ययः भवति। तेन भ्राता अस्ति अस्य इति भ्रातृबलः, पुत्रः अस्ति अस्य इति पुत्रबलः, उत्साहः अस्ति अस्य उत्साहबलः, एतेऽपि प्रयोगाः भवन्ति इति बोध्यम्। भाष्ये तावत् केवलम् एतदेव वार्तिकमत्र प्रस्तुतं। वलच् प्रकरणे अन्येभ्योऽपि दृश्यते। वलच् प्रकरणे अन्येभ्यः अपि शब्देभ्यः वलच् प्रत्ययस्य विधानं दृश्यते। तेन भ्रातृबलः, पुत्रबलः, उत्सङ्गबलः इत्यपि प्रयोगः भवति। अत्र वलच् प्रकरणे अन्येभ्योऽपि दृश्यते इति वक्तव्यं। भ्रातृबलः, पुत्रबलः, उत्सङ्गबलः इति भाष्यकारेण अत्र प्रतिपादितम्। एतदेव व्याख्यानं केवलं भाष्ये वर्तते। अग्रे तावत् सूत्रमस्ति अत इनि ठनौ इति सूत्रं वर्तते। अत इनि ठनौ इति सूत्रस्य तात्पर्यं काशिकाकारः वदति। अकारान्तात् प्रातिपदिकात् इनि ठनौ प्रत्ययौ भवतः दण्डः अस्ति इति दण्डी, दण्डिकः, छत्रः अस्ति अस्य इति छत्री, छत्रिका। यदा इनि प्रत्ययः तदा दण्डी इति दण्डी, दण्डिनौ, दण्डिनः इति रूपं निष्पद्यते। यदा ठन् प्रत्ययः तदा दण्डः अस्ति अस्य इति दण्डिकः भवति। एवं छत्री, छत्रिका। अन्यत्रस्याम् इत्यधिकारात् मतु अपि भवति। अर्थात् यत् पूर्वं सूत्रं केशात् वो अन्यतरस्याम् इति सूत्रात् अत्रापि अन्यतरस्याम् इत्यस्य अनुवृत्तिर्जायते। तेन मतु प्रत्ययः अपि अस्मात् भवति। तेन दण्डवान् क्षत्रवान् इत्यभवति। यथा दण्डी दण्डिकः तथैव दण्डवान् इति, यथा छत्री छत्रिका तथैव छत्रवान् इत्यपि रूपं भवति। प्रश्नः भवति अत इनि ठनौ इति अत इति तपरकरणं किमर्थम्? तदा उच्यते श्रद्धावान्। अत्र श्रद्धा शब्दः भवति। अत्र इनि प्रत्ययः ठन् प्रत्ययः न भवतः। एकाक्षरात् कृतः जाते सप्तम्यां च नतौ स्मृतौ। एकाक्षरात् कृतः जाते सप्तम्यां च नतौ स्मृतौ। एकाक्षरात् तावत् स्ववान् अर्थात् एकाक्षरात् कृतः। एक अक्षरः यः शब्दः वर्तते। तस्मात् अपि मतु प्रत्ययः भवति। यतः स्वः अस्ति अस्य इति स्ववान्, खः अस्ति अस्य इति खवान्। एवं कृतः कृत् प्रत्ययान्तः शब्दः वर्तते। एकाक्षरात् अपि भवति, कृदन्तात् भवति। कारकः अस्ति, कारकम् अस्ति अस्य इति कारकवान्। जातिवाचकात् शब्दादपि मतु प्रत्ययः भवति। जात तत्र व्याघ्रः अस्ति अस्य इति व्याघ्रवान्। व्याघ्रः अर्थात् व्याघ्रत्व जाति विशिष्टः। एवं सिंहवान्, सिंहार्थः सिंहत्व जाति विशिष्टः सिंहवान्। सप्तमी विषये सप्तम्यां च यथा दण्डा अस्यां सन्ति इति दण्डवती साला। एवं अपि एते अत्र एतद्वार्तिकं वर्तते। एकाक्षरात् कृतः जाते सप्तम्यां च न तौ स्मृतौ। तौ स्मृतौ इत्यर्थः अत्र इनि प्रत्ययः ठन् प्रत्ययः एतौ प्रत्ययो न भवतः इत्यर्थः। इति कारणः विषय नियमार्थः वर्तते। तेन सर्वत्र संबध्यते इत्युक्तं। तेन क्वचित् भवत्यपि। यथा कार्यम् अस्ति अस्य, हार्यम् अस्ति यस्य, तण्डुलम् अस्ति अस्य। अत्र कार्यवान्, हार्यवान्, तण्डुलवान्, तण्डुली, तण्डुलिकः इत्येवं भूताः प्रयोगाः भवन्ति। तो इत्थम् अत इनि ठनौ इति सूत्रस्य व्याख्यानम् अत्र काशिकाकारेण कृतम्। पश्यामस्तावत् भाष्ये कीदृशः विचारः वर्तते तस्य सूत्रस्य विषये। इनि ठनोः एकाक्षरात् प्रतिषेधः। एकाक्षरात् इन प्रत्ययस्य ठन् प्रत्ययस्य प्रतिषेधो वक्तव्यः। तेन स्ववान् खवान् अत्र न भवति। भाष्यकारः कथयति केवलम् एतदेव वार्तिकम् उचितं नास्ति, अन्यथा समेषां प्रयोगाणां सिद्धिः न स्यात्। तेन
एकाक्षरात् प्रतिषेधः इति न वक्तव्यम्, इतः अधिकमपि वक्तव्यम्। अतएव भाष्यकारः कथति अत्यल्पम् इदम् उच्यते। भवता एतत् कथनम् अल्पं वर्तते, बृहत् कथनीयम्। किंच बृहत् कथनीयं वर्तते? भाष्यकारः सूचयति एकाक्षरात् कृतः जाते सप्तम्यां च नतौ स्मृतौ। एकाक्षरः यः शब्दः, कृदन्तः यः शब्दः, जातिवाचकः यः शब्दः, सप्तम्यर्थे यः विवक्षितः, एवं भूताः ये शब्दाः वर्तन्ते, तेभ्यः इनि प्रत्ययः ठन प्रत्ययः एतो प्रत्ययो न भवता इत्यर्थः। यथा एकाक्षर शब्दः भवति स्व शब्दः, ख शब्दः, स्व अस्ति अस्य इति स्ववान् खवान् इत्येव रूपं भविष्यति। स्वी इति, सिकः इति, खी इति, खिकः इति रूपं न स्यात्। एवं कृदन्तत्वादपि इन प्रत्ययः ठन प्रत्ययः यथा कारकम् अस्ति अस्य इति कारकवान्, हारकम् अस्ति अस्य इति हारकवान्, अत्र क्रिया तेन क्षमतां तत्र अत्र एवं भूताः ये कृत प्रत्ययान्तः शब्दाः तेभ्यः अपि तत्र इनि प्रत्ययः ठन प्रत्ययः एतो प्रत्ययो न भवतः, तेन कारकवान् हारकवान् अत्र मतुक् प्रत्ययान्तस्यैव रूपं दृश्यते सर्वत्र। एवं जातिवाचकाः ये शब्दाः वर्तन्ते यथा वृक्षः, सिंहः, व्याघ्रः, तथा वृक्षः अस्ति अस्य, वृक्षः अस्ति अस्य, एवं तथैव अत्र व्याघ्रः अस्ति अस्य, सिंहः अस्ति अस्य। तो अत्र वृक्ष शब्दः वृक्षत्व जाति विशिष्टस्य बोधकः, प्लक्ष शब्दः प्लक्षत्व जाति विशिष्टस्य सर्वस्य बोधकः, एवं व्याघ्र शब्दो व्याघ्रत्व जाति विशिष्टस्य बोधकः, सिंह शब्दः सिंहत्व जाति विशिष्टस्य बोधकः। सप्तम्यां च अपि अनयोः तत्र विधानं न भवति। यथा दण्डा अस्यां शालायां सन्ति, दण्डाः सन्ति अस्यां शालायाम् इति विग्रहे अत्र अस्यां शालायाम् इति सप्तम्यर्थे विवक्षितः यः, तो एवं एतद् विषये अपि एतस्य प्रवृत्तिर्न भवति। तेन अत्र दण्डा अस्यां शालायां सन्ति इति विग्रहेपि अत्र दण्डमती शाला इति प्रयोगः भवति। दण्डिनी शाला, दण्डिका शाला इति प्रयोगः न भवति, निषेधात्। यदि कृतः न इत्युच्यते तदा कारी कारिकः इति न सिद्ध्यति। यदि कृतः न उच्यते अर्थात् कृत प्रत्ययन्तस्य इन प्रत्ययस्य विधानं ठन प्रत्ययस्य विधानं न भवति, तर्हि कारी कारिकः इति यौ प्रयोगो सिद्ध्यतः तयोः अत्र विधानं कथं भवितुमर्हति इति प्रश्नः भवति। तदा उच्यते एतद्विषये यदि कृतः न इत्युच्यते कारी कारिकः इति न सिद्ध्यति, अनयोः सिद्धि कथं स्यात्? तदा उच्यते तथा जातेर्न इत्युच्यते तण्डुली तण्डुलिकः इति न सिद्ध्यति। एवमेव यदा जातेः नुच्यते तण्डुली इति भवति, तण्डुलिकः इत्यपि भवति, अनयोः सिद्धि कथं स्यात्? तो एवं तर्हि नायं समुच्चयः कृतस्य जातेश्च, कृतस्य जातेश्च इति समुच्चयः नास्ति। अनयोः तत्र समुच्चयत्वेन तस्य ग्रहणं न क्रियते। तर्हि किं क्रियते? तदा यतोहि यदा जातेः ग्रहणं तथा क्रियते तर्हि तण्डुली तण्डुलिका इति प्रयोगस्य सिद्धिः न स्यात्। एवं तर्हि नायं समुच्चयः, समुच्चयोऽपि नास्ति, कृतस्य जातेश्च इति तर्हि उच्यते जाति विशेषणं कृत ग्रहणं, कृत या जाति तत्र स्यात्। कथं कारकवान् हारकवान् इति अनविधानात् न भविष्यति। अत्र अनविधानं वर्तते तदेव न भविष्यति। यद्येवं यद्येवं नार्थः अनेन यदा एतस्य प्रयोजनं तर्हि एतस्य अपि प्रयोजनं अस्ति। तदा उच्यते स्ववान् खवान् वृक्षवान् सिंहवान् व्याघ्रवान् प्लक्षवान् दण्डवान् एतेषां स्वरूपस्य तत्र कथम् एतस्य विचारः स्यात् इति प्रश्नः जायते।
कथम खवान स्ववान वृक्षवान सिंहवान व्याघ्रवान प्लक्षवान दंडा अस्याम शालायां सन्ति कथम न भवति। भाष्यकारः एकमेव उत्तरं ददाति तद्विषये अनभिधानान् न भविष्यति। एवं भूतानां प्रयोगाणां तत्र शास्त्रे प्रयोगः तथा नास्ति, अतः अनभिधानं वर्तते एतेषामेव भूतानां शब्दानाम्। इत्थम् एतत् सूत्रस्य व्याख्यानं सञ्जातम्। अग्रे सूत्रं वर्तते व्रीह्यादिभ्यश्च। व्रीह्यादिभ्यश्च इति सूत्रविषये तावत् काशिकाकारः वदति व्रीह्यादिगणपठितेभ्यः प्रातिपदिकेभ्यः इन प्रत्ययः ठन प्रत्यय इति हेतु प्रत्ययो भवतः मत्वर्थे मतु प्रत्ययोपि भवत्येव। तेन व्रीहि अस्ति अस्य इति व्रीहि व्रीहिणौ व्रीहिणा इत्यत्र इनि प्रत्ययः ठन प्रत्यय कृते से व्रीहिका इति रूपो भवति। एवं बह्निवान् अपि वर्तते। तो एवं अग्रे तावत् काशिकाकारः कथयति अत्र व्रीह्यादिगणे एव तत्र माया शब्दस्य पाठः। माया अस्ति इति मायी मायिकः मायावान्। प्रश्नः भवति न च व्रीह्यादिभ्यः सर्वेभ्यः प्रत्ययद्वय विशते किं तर्हि। अर्थात् व्रीह्यादिगणे पठिताः ये शब्दाः सन्ति तेभ्यः इनि इति प्रत्ययः ठन इति प्रत्ययः एतौ उभयौ प्रत्ययौ अत्र भवतः किम्। शिखादिभ्यः इनिर्वाच्यः इकन यव खदादिषु परिशिष्टेभ्य उभयम् इति उक्तं वर्तते। अर्थात् शिखादिगण पठितेभ्यः इनि प्रत्ययः भवति। यव खदादिषु इकन प्रत्ययः भवति। परिशिष्टेभ्यः उभयं भवति। तेन अत्र प्रयोगः अत्र सिद्ध्यन्ति। शिखा मेखला संज्ञा बलाका माला वीणा बड़वा। तो एवं एते ये शब्दाः सन्ति एतेभ्यः शब्देभ्यः इकन प्रत्ययः भवति। शिखादिभ्यः इनिः वाच्यः अत्र इनि प्रत्ययः केवलं भवति। इत्येतेभ्यः तत्र शिखादिभ्यः इनिर्वाच्यः इनि प्रत्ययः न भवति। एवं अत्र इकन यवखदादिषु यवखद कुमारी नौ इत्येतेभ्यः इकन प्रत्ययः न भवति। इकन एव न भवति, क्षम्यतां। तत्र इनिः एव न भवति अर्थात् इनि इत्यतिरिक्तं भवति प्रत्ययनिक्तो प्रत्ययः भवति। यवखद कुमारी नौ इति शब्देभ्यः इकन एव केवलं न भवति, अन्ये प्रत्ययः भवति। एवं परिशिष्टेभ्यः द्वौ अपि प्रत्ययो भवतः। ये परिशिष्टाः सन्ति तेभ्यः द्वौ अपि प्रत्ययो भवतः। व्रीहिगणं किमर्थं यावता तुन्दादिषु व्रीहि शब्दः पठ्यते इति अत्र इन ठनौ इति चकारेण विधीयते। एवं तर्हि तुन्दादिषु व्रीहिग्रहणम् अर्थग्रहणं विज्ञायते। शालयः अस्य सन्ति इति शालिनः इति प्रयोगः वर्तते इनि प्रत्ययान्तः। शाली शालिका शालिमान् इति प्रयोगत्रयम् एतस्य भवति। तत्र इनि प्रत्यये ठन् प्रत्यये मतु प्रत्यये कृते सति। व्रीहा शिखादयः पूर्वं पठिताः यवखद कुमारी नौ एते शब्दाः अपि तत्र व्रीह्यादिगणे पठिताः वर्तन्ते। शीर्षान्नयः अर्थात नय पूर्वात् शीर्षण शब्दादपि इनि प्रत्ययः ठन प्रत्ययः एतौ द्वौ प्रत्ययो भवता। तेन इनि प्रत्यये कृते सति अत्र प्रयोगः भवति। एवं यवखद इति शब्दः कुमारी इति शब्दः अग्रे तावत् अत्र विचारः भवति यत्र शीर्षान्नयः नयपूर्वात् शीर्ष शब्दात् अपि इनि प्रत्ययः ठन् प्रत्ययः भवति। तो एवं
अत्र अशीर्षि अशीर्षिकः इति प्रयोगौ अत्र दत्तौ वर्तेते। भाष्यकारः कथयति शिखादिभ्यो इनिर्वाच्य ईकन यवखदादिषु एतत् वार्तिकं पठितमत्र श्लोकवार्तिकम्। अर्थात् शिखादिगणपठितेभ्यः इनि प्रत्ययः भवति, यव खद प्रभृतिभ्यः शब्देभ्यः इकन प्रत्ययः भवति। किं प्रयोजनं? नियमार्थम्। इनिरेव शिखादिभ्यः इकन्नेव यव खदादिभ्यः इति नियमार्थम् एतत् सूत्रं वर्तते। तो एवं एतद् विषये उच्यते शिखा यव खदादिभ्यः नियमस्य अवचनं निवर्तकत्वात्। अर्थात् शिखा यव खद आदि गणपठितेभ्यः शब्देभ्यः नियमस्य अवचनम् अर्थात् नियमः न कथनीयः। कथं? निवर्तकत्वात्। शिखा यव खदादिभ्यः नियमस्य अकथनं किं कारण? निवर्तकत्वात्। किं निवर्तकम्? अनभिधान अर्थात एवं भूतानां प्रत्ययान्तानां शब्दानां प्रयोगः न भवति इति कृत्वा अत्र रुचिकरम् इत्येव अत्र उक्तमस्ति। अग्रे तावत् सूत्रं भवति एक गो पूर्वाठ्ठय नित्यम्। एक गो पूर्वाठ्ठय नित्यम् इति सूत्रस्य किं तात्पर्यम्? काशिकाकारस्तावत् प्रतिपादयति यत एक पूर्वात् गो पूर्वाच्च प्रातिपदिकात् नित्यं ठय प्रत्ययस्य विधानं भवति। कुत्र? मत्वर्थे। यथा एक शतम् अस्ति अस्य इति विग्रहे अत्र ठन् प्रत्ययः भवति। एगो पूर्वात् ठय नित्यं तेन ऐकशतिकः एक शतं संख्या अस्ति एवं तत्र कदाचित् विग्रहः कर्तुं शक्यते। एक शतम् इति संख्या अस्ति अस्य इति ऐकशतिकः। एक विंशतिः एक सहस्रम् इति संख्या अस्ति अस्य पदार्थ विशेषस्य तेन ऐकशतिका महाहतिका इति रूपं भवितुमर्हति। तो इत्थम् एतस्य विचारः अत्र कथितः वर्तते। तेन अत्र किं भवति? एक शतम् अस्याः अस्ति इति ऐकशतिकः अत्र ठन् प्रत्यये कृते ऐकशतिकः भवति। एवं एक सहस्रम् अस्ति ठञ् प्रत्ययः। एक गोपूर्वात् ठञ् नित्यं ठञ् प्रत्ययः भवति मत्वर्थ विषये। अत्र एक शतम् अस्ति अस्य इति ऐकशतिकः ठन् प्रत्ययान्तः। एवमेव एक सहस्रम् अस्ति ऐकशतिकः। अग्रे तावत् उच्यते गौशतिकः गौसहस्रिकः इत्यपि अत्र ठन् प्रत्ययस्य उदाहरणं वर्तते। गोपूर्वात् एक पूर्वात् ऐक भवति ऐकशतिकः ऐकसहस्रिकः। गोपूर्वात् भवति गौशतिकः गौसहस्रिकः इत्येवं तो एवं अत्र विचारः जायते। अग्रे तावत् विचारः प्रवर्तते यत अत इत्येव अकारान्तादेव भवति। यथा एक शतम् अकारान्तं एक सहस्रम् अकारान्तं वर्तते। एक विंशतिः शब्दः इकारान्तः वर्तते अतः अत्र न भवितुमर्हति। एक विंशतिः अस्ति अस्याः तत्र न भवति। अग्रे तावत् काशिकाकारः वदति कथम् ऐकगविकः पुनः प्रयोगः कथं भवति? उच्यते समासान्ते कृते। अत्र समासान्त ठस् प्रत्ययः भवति। पुनः अत्र डिन् तत्र ठन् प्रत्यये कृते सति अयं प्रयोगः सिद्ध्यति। कथं गौषटिकः प्रकृतिशतेन समानः अर्थः सकल। तो एवं अग्रे तावत् उच्यते
कथम एक गविकः समासान्ते कृते भविष्यति। अत्र टच इति समासान्ते प्रत्यय कृते सति एक गविकः इति प्रयोगो भवति, कोष्ठटिकः इति प्रयोगो भवति। षष्ठी शब्देन समानार्थः षडक शब्दः अस्ति, ततः भविष्यति। अवश्यं च अत इत्यनुवर्तनम् एक अत्र षष्ठी शब्द क्षमताम् अवश्य अतः इत्यनुवर्तको द्वन्द्वोपताप गरिहात् के इत्येवम् आद्यर्थम् अत्र वर्तते। नित्यग्रहणं मत्वा बाधनार्थं कथम एक द्रव्यवत्वात् इति नैव अयं साधु उच्यते। एको एकेन वा द्रव्येन द्रव्यत्वं तत्र नित्यग्रहणं मत्वा बाधनार्थं एक द्रव्यवत्वात् इति यत् कथनं वर्तते। कथम एतत्साधुता उच्यते नैव अयं साधु एकेन वा द्रव्यवत्वात् समर्थनीयम्। एक द्रव्य सत्य तथा वक्तुं शक्यते। एवं रूपेण एतस्य व्याख्यानम् अत्र कैयटेन कृतं वर्तते, काशिकाकारेण कृतं वर्तते। अग्रे तावत् वयं पश्यामः भाष्ये तावत् कीदृशः विचारः वर्तते। भाष्यकारः अत्र नित्यग्रहणं किमर्थम् इत्येव पृच्छति। विभाषा माभूत् वैकल्पिकी प्रवृत्तिः सा तदर्थं नित्यग्रहणं वर्तते। नै तदस्ति प्रयोजनं पूर्वस्मिन्नेव योगे विभाषा ग्रहणं निवृत्तम्, अतः अत्र न भवितुमर्हति। एवं तर्हि सिद्धे सति यन् नित्यग्रहणं करोति तद् ज्ञाप्यति आचार्यः प्रागेव एतस्मात् योगात् विभाषा इत्यनुवर्तते। अतः तस्यापि अनुवृत्तिः अत्र न स्यात्, एतदर्थं नित्यग्रहणं चरितार्थं भवति। अतः इत्यनुवर्तते उताहो न अतिनिठिनौ इत्यस्मात् अतः इत्यस्य अनुवृत्तिरत्र भवति न वा इति प्रश्नः। तत्र प्रश्नस्य उपरि प्रश्नः भवति किञ्चातः, अर्थात् तस्य प्रयोजनं किं स्यात्। यद्यनुवर्तते ऐकगविकः इति न सिद्ध्यति, समासान्ते कृते तत्र अकारान्तः भविष्यति। एवमपि गोषटिकः न सिद्ध्यति, अथ इति निवृत्तम् तेन भवतुं निवृत्तम् ये कस्मान् न भवति गोविंशतिः अस्य अस्ति इति अविधानात् न भवति। एवम् अत्र विचारः वर्तते। अग्रे तावत् सूत्रं वर्तते रूपादाहत प्रशंसयोर्यत्। अत्र एतस्य सूत्रस्य व्याख्यानं करोति अत्र काशिकाकारः। सः कथयति आहत अर्थात रूप शब्दात् तत्र यत् प्रत्ययः भवति आहत इत्यर्थे प्रशंसा इत्यर्थे। आहत प्रशंसा विशिष्टार्थे वर्तमानात् रूप शब्दात् अत्र यत् प्रत्ययः भवति मत्वर्थे। आहतं रूपम् अस्य इति रूप्यः दीनारः, रूप्यः केदारः, रूप्यं कार्षापणं, प्रशस्तं रूपम अस्ति अस्य इति रूप्यः पुरुषः, निघातिकाताडनादिना दीनारादिषु रूपम यदुच्यते तत् आहतम् इत्युच्यते। आहत प्रशंसयोरिति किं रूपवान्। एतस्य ग्रन्थस्य तात्पर्यम् इत्थमस्ति यत् आहत प्रशंसे इति प्रकृत्युपदे, अर्थात् आहत अर्थे एवमेव प्रशंसार्थे रूप शब्दात् यः प्रत्ययः भवति इति प्रकृत्योपाधि इत्यस्य तात्पर्यम्। आहत प्रशंसा विशिष्टार्थे वर्तमानात् रूप शब्दात् यः प्रत्ययः भवति मत्वर्थे इति सूत्रार्थः निष्पद्यते। आहतं रूपम् अस्य इति आहतार्थे विद्यमानः यः रूप शब्दात् तस्मात् यत् प्रत्यय कृते सति रूप्यः दीनारः। एवमेव आहता प्रशंसा अस्ति अस्याः। एवं अत्र विचारः भवति। अग्रे तावत् यः विचारः पूर्वं कृतः यत् प्रशस्तं रूपम् अस्ति अस्य सः रूप्यः पुरुषः प्रशस्तार्थे वर्तते। निघातिकाताडनादि विषये
एवं एतद्विषये विचारः अत्र कथितः वर्तते। अग्रे तावत् आहत प्रशंसयोरिति किमर्थं तदा उच्यते रूपवान्। अत्र न तु आहतार्थे न तु प्रशंसार्थे रूपं वर्तते। यः प्रकरणे अन्येभ्यः दृश्यते इति वक्तम् इत्यवार्तिकम् अत्र विवर्तते। तेन हिम्याः पर्वताः गुण्याः ब्राह्मणाः इत्यपि सिद्ध्यति। एतस्मिन् विषये काशिकाकारः किं क्षम्यतां भाष्यकारः किं वदति। भाष्यकारः कथयति यत् प्रकरणे अन्येभ्यः अपि दृश्यते, अर्थात् न केवलं रूप शब्दात् एव आहत प्रशंसयोः यत् प्रत्ययः भवति, अन्येभ्यः अपि शब्देभ्यः आहतार्थे प्रशंसार्थे भवति। यत् प्रकरणे अन्येभ्यः अपि दृश्यते इति वक्तव्यं हिम्याः पर्वताः गुण्याः ब्राह्मणाः। अत्र हिम शब्दात् यत् प्रत्यय कृते सति हिम्याः पर्वताः। हिमः अस्ति येषु ते हिम्याः, गुणाः सन्ति येषु ते गुण्याः। एवं रूपेण एतस्य व्याख्यानम् अत्र कृतम्। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।